मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये त्वं श्रीरूपेन्द्र सदने मदनैकमातः ज्योत्स्नासि चन्द्रमसि चन्द्रमनोहरास्ये सूर्ये प्रभासि च जगत्त्रितये प्रभासि लक्ष्मी प्रसीद सततं नमतां शरण्ये त्वं जातवेदसि सदा दहनात्मशक्तिः वेदास्त्वया जगदिदं विविधं विदध्यात् विश्वम्भरोऽपि बिभ्रुयादखिलं भवत्या लक्ष्मी प्रसीद सततं नमतां शरण्ये त्वत्यक्तमेतदमले हरते हरोऽपि त्वं पासि हंसि विदधासि परावरासि ईड्यो बभूव हरिरप्यमले त्वदाप्त्या लक्ष्मी प्रसीद सततं नमतां शरण्ये शूरः स एव सगुणी सबुधः स धन्यः मान्यः स एव कुलशीलकलाकलापैः एकः शुचिः स हि पुमान् सकलेऽपि लोके यत्रापतेत्तव शुभे करुणाकटाक्षः यस्मिन् वसेः क्षणमहो पुरुषे गजाश्वे स्त्रैणे तृणे सरसि देवकुले गृहेन्ने रत्ने पतत्रिणि पशौ शयने धरायां सश्रीकमेव सकले तदिहास्ति नान्यत् त्वत्पृष्टमेव सकलं शुचितां लभेतत् त्वत्यक्तमेव सकलं त्वशुचिः लक्ष्मी त्वन्नाम यत्र च सुमङ्गलमेव तत्र श्रीविष्णुपत्निकमले कमलालयेऽपि लक्ष्मीं श्रियं च कमलां कमलालयायां पद्मां रमां नलिनयुग्मकरां च मां च क्षीरोदजाम् अमृतकुम्भकरामिरां च विष्णुप्रियामिति सदा जपतां क्व दुःखम् सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षी त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये।